नमः सर्वमातृभ्यः। मातरः संसारस्य आधारः, जीवनस्य आधारशिलाः च। माता सर्वस्य जीवनस्य प्रथमगुरुः। तस्याः चरणयोः सेवा एव धर्मस्य प्रथमं लक्षणं। मातृः प्रेम, करुणा, संवेदना च संसारस्य कोणेषु कोणेषु प्रकटिताः। यथा सूर्यः सर्वत्र प्रकाशयति, तथैव माता अपि सर्वत्र स्नेहं प्रकाशयति। जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। माता न केवलं शरीरस्य पालनं करोति, अपि तु आत्मनः सर्वधनम् अपि। धन्योऽस्मि यः मातुः कृपया जीवनं शोभनं जातं, तस्याः चरणयोः प्रणमामि। मातृदेवो भव। माता जीवनस्य आद्यदेवता अस्ति। तस्याः सेवा सर्वोच्चं कर्तव्यम् अस्ति। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव।